पतिकं हवामहे कविं कवीनाम् उपमश्रवस्तमं ज्येष्ठराजं ब्रह्मणस्पद आनः शृण्वन्नोतभस्येतु सादनं प्रणो देवी सरस्वती वाचेभिर्वाजिनीपते श्रीमहागणाधिपतये नमः सरस्वत्यै नमः श्रीगुरुभ्यो नमः हरिः ओम्। अस्य श्रीरुद्राध्यायः प्रश्नमहामन्त्रस्य अनुष्टुप्छन्दः। नमः शिवायेति बीजं महादेवायेति कीलकं श्रीसाम्बसदाशिवप्रसादसिद्धर्थे जपे अभिषेके विनियोगः। अग्निहोत्रात्मने अंगुष्ठाभ्यां नमः तरषपूर्णमासात्मने तर्जनीभ्यां नमः चातुर्मास्यात्मने मध्यमाभ्यां नमः निरूढपशपञ्चात्मने अनामिकाभ्यां नमः ज्योतिष्ठोमात्मने कनिष्ठिकाभ्यां नमः सर्वकृतात्मने करतलकरविष्टाभ्यां नमः अग्निहोत्रात्मने हृदयाय नमः दर्शपूर्णमासात्मने सरसे स्वाहा चातुर्मास्यात्मने शिखाय भेटे निरूढपशपञ्चात्मने कवचाय हुं ज्योतिष्ठोमात्मने सर्वकृतात्मने हस्त्राय पटे भूतभस्रवणदिग्बन्धः ध्यानं शञ्च मे मगश्च मे प्रियञ्च मे नकापश्च मे कापश्च मे शौ मनसश्च मे भद्रञ्च मे शेकश्च मे वस्यश्च मे गसश्च मे भगश्च मे द्रविणञ्च मे क्षेमश्च मे धृतिश्च मे विश्वञ्च मे महश्च मे संविश्च मे ज्ञात्रञ्च मे प्रसूश्च मे प्रसूश्च मे शीरञ्च मे लयश्च मे रतञ्च मे हृदञ्च मे एक्ष्मञ्च मे नामयश्च मे जीवादश्च मे दीर्घायुत्वञ्च मे नमित्रञ्च मे भयञ्च मे शुकञ्च मे सेगनञ्च मे सूषाच मे सुदिनञ्च मे ओं शान्तिः शान्तिः शान्तिः। नमस्ते रुद्रमण्यम उदोदगिषवे नमः यादगिष शिवतमा शिवं भवोवते दनुः यादे रुद्रशिवा तनोरघोरा पापकाशिनी यामिषं गृह्णन्तः हस्तेभिः परशस्तवे शिवेन वचसा त्वाग्रसाक्षावतामसि अध्यवोचदिति वक्ताः प्रथमो दैव्योऽभिषक् असौ व्यस्ताम्रो अरुण उत बब्लिश्य मङ्गलः असव्यो वसर्पदनीलग्रीवो विलोहितः उथैनं विश्वा भूतानि हृदष्टो मृडयादिनः अथो ये अस्य सत्त्वानो हन्तेभ्यो करन्नमः यास्ते अस्तैषवः परादा भगवपा शीलशल्यानामका शिवो नः समना भव अनेषन्नस्ये शिव आभुरस्य निषङ्गतिः तया अस्मान् विश्वदस्तमयक्ष्मया परिभुजा उपाभ्याम् उत ते नमो बाहुभ्यां तव तन्मने अथो य इषुदिस्तवारे अस्मन्निदेहितम् नमस्ते अस्तु भगवन् विश्वेश्वराय महादेवाय त्र्यम्बकाय त्रिपुरान्तकाय त्रिकालाग्निकालाय कालाग्निरुद्राग्निनीलकण्ठाय मृत्युञ्जयाय सर्वेश्वराय सदाशिवाय श्रीमन्महादेवाय नमः। वृक्षेभ्यो हरिकेशेभ्यः पशूनां पतये नमो नमः सस्मिञ्जरागद्विषीमते पतीनां पतये नमो नमः भव्युषाग्निव्याधिनेन्नानां पतये नमो नमो हरिकेशाय पपीदिने पतये नमो नमः भवस्य हेत्ये जगदां पतये नमो नमो रुद्राय तथाविने क्षेत्राणां पतये नमो नमः सूताय हन्त्याय वनानां पतये नमो नमो रोहिताय सपतये वृक्षाणां पतये नमो नमो मन्त्रिणे वाणिजाय कक्षाणां भवन्तगे वारिवस्कृताय औषधीनां पतये नमो नमो उच्चैर्घोषाय ग्रन्थगदे पत्तीनां पतये नमो नमः कृत्स्नवीतागधावते सत्त्वनां पतये नमः नमः सहमानाय व्याधिना पतये नमो नमः कगुभागिनि शङ्गिने स्थेनानां पतये नमो नमो निशङ्गिन इषुधिमते तस्कराणां पतये नमो नमो वञ्चते परिवञ्चते पतये नमो नमो निचेरवे परिचरायारण्याणां पतये नमो नमः सृगाभिभ्यो जिगागंसभ्यो मुष्णतां पतये नमो नमो सिमभ्यो नक्तं चरभ्य प्रगृन्तानां पतये नमो नम उष्णीशिने गिरिजराय कुलञ्चानां पतये नमो नम इषिमभ्यो तन्वाणिभ्यश्च वो नमो नमः आतन्वानेभ्यः प्रतिदधानेभ्यश्च वो नमो नमः आयच्छद्भ्यः विसृजद्भ्यश्च वो नमो नमोऽस्यद्भ्यो विद्यद्भ्यश्च वो नमो नमः आसीनेभ्यः शयानेभ्यश्च वो नमो नमः स्वपभ्यो जाग्रभ्यश्च वो नमो नमस्तिष्ठभ्यो धावद्भ्यश्च वो नमो नमः सपाभ्यः सपापतिभ्यश्च वो नमो नमो अश्वेभ्योऽश्वपतिभ्यश्च वो नमः नम आव्याधिनीभ्यो विविध्यन्तीभ्यश्च वो नमो नमो हनाभ्यस्त्रगुंहतीभ्यश्च वो नमो नमो गृत्सेभ्यो गृत्सपतिभ्यश्च वो नमो नमो व्रातेभ्यो
भ्रातपतिभ्यश्च वो नमो गणेभ्यो गणपतिभ्यश्च वो नमो विरूपेभ्यो विश्वरूपेभ्यश्च वो नमो महभ्यः चुल्लकेभ्यश्च वो नमो रतेभ्यो रतेभ्यश्च वो नमो रतेभ्यो रतपतिभ्यश्च वो नमः सेनाभ्यश्च वो नमो नमः क्षत्रभ्यः संगृहेतृभ्यश्च वो नमस्तक्षभ्यो रतकारेभ्यश्च वो नमः कुलारेभ्यः कर्मारेभ्यश्च वो नमः पुञ्जिष्टेभ्यो निषादेभ्यश्च वो नमः इषगृभ्यो दन्वगृभ्यश्च वो नमो बृहयिभ्यश्च वो नमः श्वभ्यश्चपतिभ्यश्च वो नमः भवाग च रुद्राग च नमः शर्वाग च पशुपतगे च नमो नीलग्रीवाग च शतिकण्ठाग च नमः कवर्दिने च नमः सहस्राक्षाग च शतधन्वने च नमो गिरिशाग च शिविष्टाय च नमो मेढक्तवाय देशमदे च नमो ह्रस्वाग च वामन नमो बृहते च वर्षीयते च नमो वृद्धाग च संवृद्धने च नमो अघ्रियाग च प्रथमाग च नम आशवे च जिराग च नम शीभ्याग च नम ऊर्म्याग च वस्वन्याग च नम श्रोतस्याग च द्वीप्याग च नमो ज्येष्ठाग च कनिष्ठाग च नमः पूर्वजाग च परजाग च नमो मध्यमाग च पकल्पाग च नमो जगन्याग च बुद्धियाग च नमः सोभ्याग च प्रतिसर्याग च नमो याम्याग च क्षेम्याग च नम उर्वर्याग च खल्याग च नम श्लोक्याग च वसान्याग च नमो कक्ष्याग च नम श्रवाग च प्रतिश्रवाग च नम आशुषेनाग च आशुरधाग च नम चापभिन्ददे च नमो वर्विने च वरूतिने च नमो भिल्विने च कवचिने च नम श्रुताग च श्रुतसेनाग च नमो दुन्दव्याग च हनन्याग च नमो दृष्णवे च प्रमृषाग च नमो धूताग च प्रहिताग च नमो निषङ्गिने च शुधिमदे च नमस्तीक्ष्णे च वेचागिदिने च नमः स्वागिदाग च पत्याग च नमः काट्याग च नीत्याग च नमः सोप्याग च सरस्याग च नमो नाभ्याग च वैशन्ताग च नमः प्याग च वट्प्याग च नमो वर्ष्याग च वर्ष्याग च नमो मेध्याग च विद्युद्याग च नम इन्द्रियाग च तप्याग च नमो रेश्मियाग च नमो वास्तव्याग च वास्तुभाग च नमः सोमाग च रुद्राग च नमस्ताम्राग च अरुणाग च नमः शङ्गाग च पशुपतगे च नम उग्राग च भीमाग च नमो धूरेवताग च नमो हन्त्रे च हनीयशे च नमो वृक्षेभ्यो हरिकेशेभ्यो नमस्ताराग नमः शम्भवे च मयोभवे च नमः शङ्कराग च मयस्कराग च नमः शिवतराग च नमस्तीर्त्याग च कूल्याग च नमः पार्याग च वार्याग च नमः प्रथरणाग चोत्तरणाग च नमः आतार्याग च लाध्याग च नमः सष्प्याग च नमस्त्रिगप्याग च प्रवाह्याग च नम इरण्याग च प्रवथ्याग च नमः किकुंशिलाग च क्षयनाग च नमः कपर्दिने च पुलस्तगे च नमो नमः काट्याग च कव्वरेष्टाग च नमो हृदयाग च निवेश्प्याग च नमः पाकं सव्याग च रदस्याग च नमः सष्प्याग च हरित्याग च नमो लोप्याग च लप्याग च नमः ऊर्म्याग च शूर्म्याग च नमः पन्नाग च पर्णसत्याग च नमो भगुरमानाग च भिघ्नते च नमः आखिरते च प्रखिरते च नमो वक्किरिकेभ्यो देवानागुंहृतकेभ्यो नमो विचिन्वक्केभ्यो नमः आनिर्हतेभ्यो नमः आमीवक्केभ्यः द्रापे अन्तसस्पते दरिद्रन्नीललोहितां येषां पुरुषाणाम् येषां पशूनाम् आभेर्मा रोमो येषां किञ्चनामवत् यादे रुद्र शिवा विश्वाहभेषजी शिवा रुद्रस्य भेषजी तयानो मृडजीवसे इमागं रुद्रागतवसे कवर्धिने प्रभरामहे मथिं मिता नश्यमसद्धिपते चतुष्पदे विश्वं पुष्टं ग्रामे अस्मन्ननातुरं वृणानो रुद्रोतनो मयस्कृते क्षगत्पीराग नमसा विधेमते पिता तदस्यामतव रुद्रप्रणीतौ मानो महान्तमतमानो अर्भकं मानवक्षं तवतमानवक्षितं मानो वदेः पितरं मोधमातरं तनवो रुद्ररीर्षाभामानश्लोके तनगेमान आगिषिमानो घोषमानो वीरान्मानो रुद्रभापितो हदीर्हविश्वन्तो नमसा विधेमते आराध्ने घोग्न उतपूर्षग्ने क्षगत्वीरागसुं नमस्मेते अस्तो रक्षाजनो भब्रूहिताजन शर्म गच्छद्दिपर्ह आहा श्रुतिश्रृङ्गवानं बृहन्नवेदमुग्रं वृणाज विद्रे रुद्रस्तवानो
अस्पन्निपबन्धु सेनाः परिणो रुद्रस्य हेतुर्वृणक्तपरिद्वेषस्य धर्मद्रगायोः अपस्थिरामगमत् तोकागतनयाय मृडयामेडुष्टमशिवतमशिवो नः समना भव परमे वृक्षागतिर्विधानकृत्यम्बुसा न आचरदनागं बिभ्रदाहि विकिलितविलोहित नमस्ते यास्ते सहस्रकं वेतयोन्यमस्पन्निपबन्धुताः सहस्राणि सहस्रदा बाहुवोस्तव हेतयः भगवः पराचीनामुकाकृति सहस्राणि सहस्रशो ये रुद्रा अधिभूम्यां तेषागं सहस्रयोजने वदन्वान् अस्मिन् महत्यर्णवे एन्तरिक्षे भवा अति नीलग्रीवा श्रुतिकण्ठाः सर्वातः क्षमाचराः नीलग्रीवा धिवगं रुद्रा वश्यताः ये वृक्षेषु तस्मिञ्जरा नीलग्रीवा विलोहिताः ये भूतानाम् अधिपतयो विशिखाशक्कपर्दिनः ये अन्ये शिवपतो जनान् ये पदां पदरक्षयैलवृथाय वितः ये तीर्थानि प्रतरन्ति सृगावन्तोऽनिशङ्गिनः य एतावन्तः सभूयागं सविशो रुद्रापि तस्तिरे तेषागं सहस्रयोजने वधन्वानि तन्मसे नमो रुद्रेभ्यो ये पृथिव्यां येऽहं दरक्षगे दिव्येषामन्नम्बादो दशः प्राचीर्दश दक्षिणा दशः प्रतीचे दशोदी चेदशोर्ध्वास्तेभ्यो नमस्ते नो मृडयन्त देयं जिष्मो यस्य नो जम्बेधिदामे त्र्यम्बकं यजामहे सुगन्धिं पुष्टिवर्धनं मुर्वार्कं पवन्तनामृत्यो मृक्षीयमामृतात् यो रुद्रो अग्नव्यो अप्सयवोषदेशयो रुद्रो विश्वाभवना विवेश तस्मै विश्वसक्षिगदमे ददस्या इक्ष्वा महेशौः मनसागिरुद्धन्नमोः मृद्ये मम सरलदवस्यायं मे अयं मे विश्वभेः सुजोजकं शिवाभिवर्हिणः ये ते सहस्रमगिदं पाशामृत्योमर्त्याय हन्तवेदान् यज्ञस्य मायया मृत्यवे स्वाहा मृत्यवे स्वाहा ॐ नमो भगवते श्रीरुद्राय विष्णवे मृत्युर्मे पाहि प्राणानां ग्रन्थिरसरुद्रमा तेनानेनाभ्यागस्व नमो रुद्राय विष्णवे मृत्युर्मे पाहि सदाशिवो अग्ना विष्णो सजोषेमा वर्धन्तु वाङ्गिरः जुम्नेर्भाजे विराजतं वादश्च मे प्रसवश्च मे प्रेदिश्च मे प्रसिद्धिश्च मे निधिश्च मे गरुडश्च मे स्वरश्च मे श्लोकश्च मे श्रावश्च मे हृदिश्च मे ज्योतिश्च मे शिवश्च मे प्राणश्च मे पानश्च मे व्यानश्च मे सुश्च मे चित्तं च महादीतं च मे वाक् च मे मनश्च मे चक्षुश्च मे श्रोत्रं च मे दक्षश्च मे फलं च मवोजश्च मे सहस्रम आयुश्च मे जरा च मे आत्मा च मे तनोश्च मे शर्म च मे वर्म च मे गाणि च मे स्थानि च मे परोगं मे ज्यैष्ठ्यं च आधिपत्यं च मे मन्युश्च मे भामश्च मे अम्बश्च मे अम्बश्च मे जेमा च मे महिमा च मे वरिमा च मे प्रतिमा च मे वर्ष्मा च मे द्राहुया च मे वृद्धं च मे सत्यं च मे शुद्धा च मे जगश्च मे धनं च मे क्षितिश्च मोदश्च मे जातं च मे जनिष्यमानं च मे सूक्तं च मे सुकृतं च मे विद्यं च मे वेद्यं च मे भूतं च मे भविष्यश्च मे सुखं च मे सुपतं च मरुद्धं च मरुद्यश्च मे क्लिप्तिश्च मे मतिश्च मे सुमतिश्च मे शञ्च मे मयश्च मे प्रियं च मे कामश्च मे कामश्च मे शौमनसश्च मे भद्रं च मे श्रेयश्च मे वस्यश्च मे गसश्च मे भगश्च मे द्रविणं च मे दत्ताच मे दत्ताच मे क्षेमश्च मे धृतिश्च मे विश्वं च मे महश्च मे संविश्च मे ज्ञात्रं च मे शूश्च मे प्रसूश्च मे सीरं च मे लगश्च मृतं च मे मृतं च मे क्ष्मं च मे नामकश्च मे जीवादश्च मे दीर्घायुध्वं च मे नमित्रं च मे भयं च मे शुकं च मे शयनं च मे सुदिनं च मे वोच्च मे सूनृता च मे पयश्च मे कृतं च मे मद च मे सत्यश्च मे सप्पीतिश्च मे दिश्च मे औद्भिद्यं च मे रगश्च मे रागश्च मे पुष्टं च मे पुष्टिश्च मे विभुज मे प्रभुज मे भगुज मे भूयश्च मे पूर्णं चरं च मे कृतिश्च मे कूयवाश्च मे नं च मे क्षश्च मे यवाः च मे माशाः च मे तिलाः च मे मुद्गाः च मे कल्वाः च मे गोधूमाः च मे मिश्राश्च मे श्यामाकाः च मे नीपालाः च मे अश्मा च मे मृत्तिका च मे ग्रेयश्च मे पर्वताः च मे शिखदाश्च मे वनस्पतयश्च मे हिरण्यं च मे गश्च मे शीशं च मे द्रपुश्च मे श्यामं च मे लोहं च मे वीरदश्च मोषधयश्च मे कृष्णपत्यं च मे ग्राम्याश्च मे पशवारण्याश्च यज्ञेन कल्पन्तां विद्यं च मे विद्युश्च मे भूतं च मे भूतिश्च मे वसुश्च मे कर्म च मे शक्तिश्च मे अर्थश्च मे येमश्च मे दिश्च मे गतिश्च मे अग्निश्च मे इन्द्रश्च मे सोमश्च मे इन्द्रश्च मे सविता च मे इन्द्रश्च मे सरस्वती च मे इन्द्रश्च मे पूषा च मे इन्द्रश्च मे बृहस्पतिश्च मे इन्द्रश्च मे वरुणश्च मे
इन्द्रस्य मे तुष्टा च मे इन्द्रस्य मे धाता च मे इन्द्रस्य मे विष्णुश्च मे इन्द्रस्य मे विष्णौ च मे इन्द्रस्य मे मरुतश्च मे इन्द्रस्य मे विश्वे मे देवा इन्द्रस्य मे इन्द्रस्य मे अन्तरिक्षं च मे इन्द्रस्य मे द्यौश्च मे इन्द्रस्य मे यस्य मे इन्द्रस्य मे पूर्ता च मे इन्द्रस्य मे प्रजापतिश्च मे इन्द्रस्य मे अगुंसश्च मे रश्मिश्च मे दाहभ्यश्च मे जपतिश्च मे उपगुंसश्च मे आश्विनस्य मे प्रतिप्रस्थानस्य मे शुक्रस्य मे मन्दीचमा गरेणस्य मे वैश्वदेवस्य मे ध्रुवस्य मे वैश्वानरस्य मरुतग्रहस्य मे दिग्राह्याश्च मे इन्द्राग्यस्य मे वैश्वदेवस्य मे मरुत्वदीयाश्च मे आदित्यस्य मे सावित्रस्य मे सारस्वतस्य मे पौष्णस्य मे वाग्नेवदस्य मे हार्यौजनस्य मे इद्मस्य मे बर्हिस्य मे वेदिश्च मे दृष्णियाश्च मे ग्रामाणस्य मे सर्वस्य मे उपरवास्य मे दृषपणे च मे द्रोणकलशस्य मे वायव्यान् च मे पौदपस्समातपनीयस्य आग्नेर्दञ्च मे वृद्धानञ्च मे गृहास्य मे सदस्य मे पुरोडाशाश्च मे भगृतस्य मे हृदाकारस्य मे अग्निस्य मे गर्भस्य मे अर्कस्य मे सूर्यस्य मे प्राणस्य मे मेधस्य मे पृथिवीस्य मे दिदिस्य मे दिदिस्य मे कुलरसस्य मे घेन कल्पन्तामिस्य मे सामत मे सोमस्य मे यजुस्य मे दीक्षा च मे तपस्य मरुदस्य मे व्रतञ्च मे होरात्र्यः पृष्ठापगतनिद्रे च मे घेन कल्पेतां गर्भाः मे वस्याश्च मे त्रैविश्च मे त्रैवीच मे पञ्चावी च मे त्रिवत्सश्च मे त्रिवत्साच मे तुर्यवाच मे तुर्यौही च मे पष्टवाच मे पष्टौही च मोक्षाच मे वशाच मे ऋषभस्य मे वेहश्च मे नृत्वाञ्च मे धेनुश्च म आयुर्यज्ञेन कल्पतां प्राणो यज्ञेन कल्पताम् अपानो श्रोत्रं यज्ञेन कल्पतां मनो यज्ञेन कल्पतां वाक् यज्ञेन कल्पताम् आत्मा यज्ञेन कल्पतां यज्ञो यज्ञेन कल्पताम् एका च मे तिस्रश्च मे पञ्च च मे सप्त च मे नव च मे एकादश च मे पञ्चदश च मे सप्तदश च मे नवदश च मे एकविंशतिश्च मे त्रयोविंशतिश्च मे पञ्चविंशतिश्च मे नवविंशतिश्च मे एकत्रिंशश्च मे त्रयस्त्रिंशश्च मे चतस्रश्च मे षोडश मे द्वादश च मे षोडश च मे विंशतिश्च मे चतुर्विंशतिश्च मे द्वात्रिंशश्च मे षट्त्रिंशश्च मे चत्वारिंशश्च मे चतुश्चत्वारिंशश्च मे चत्वारिंशश्च मे पादश्च प्रसवश्चाभिजश्च ग्रदश्च सुवश्च मूर्धा च द्यागणश्चान्त्यश्च भौवनश्च भुवनश्चाधिपतिश्च हिडादे बहोर्मणर्घ्यणे बृहस्पतिरुद्धामदानि देवासोक्तवा सर्वपृथिवीमातर्माहि कुंशेर्मधुमनिष्ये मधुजनिष्ये मधुवक्ष्यामि मधुमदिष्यामि मधुमदीं देवेभ्यो वाचमभ्याजगुं दुरस्रोषेण्याः मनुष्येभ्यस्तं मा देवा वन्तु शोभायै पितरो नु वदन्तु ॐ शान्तिः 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 हर हर नमः पार्वतीपतये निधनपतये नमः निधनपतान्तिकाय नमः ऊर्ध्वाय नमः हिरण्याय नमः सुवर्णाय नमः दिव्याय नमः दिव्यलिंगाय नमः सद्यो जातं प्रपद्यामि सद्यो जाताय वै नमो नमः भवेनाधिभवे भवस्ममा भवोद्भवाय नमः वामदेवाय नमो ज्येष्ठाय नमः श्रेष्ठाय नमो रुद्राय नमः कालाय नमः कलविकरणाय नमो भलविकरणाय नमो भलाय नमो भलः प्रमथनाय नमः सर्वभूतदमनाय नमो मनोन्मनाय नमः एभ्यो घोरेभ्यो घोरघोरथरेभ्यः सर्वेभ्यः सर्वशर्वेभ्यो नमस्ते अस्तु रुद्ररूपेभ्यः पुरुषाय विद्महे महादेवाय धीमहि तन्नो रुद्रः प्रचोदयात् ईशानः सर्वविद्यानाम् ईश्वरः सर्वभूतानां ब्रह्माधिपतिर्ब्रह्मणोऽधिपतिः ब्रह्मा शिवो मे अस्तु सदा शिवो नमो हिरण्यवाहवे हिरण्यवर्णाय हिरण्यरूपाय हिरण्यपतये उमापतये पशुपतये नमो
नमः ऋतगुं सत्यं परं ब्रह्मपुरुषं कृष्णपिङ्गलं मूर्ध्वरेतं विरूपाक्षं विश्वरूपाय वै नमो नमः नारायणाय विद्महे वासुदेवाय धीमहि तन्नो विष्णुप्रचोदयात् गन्धद्वारां तुरादर्शान् नित्यपुष्टां गरीहिणीमीश्वरीगुं सर्वभूतानां तामिहोपप्वये श्रियं मनसः काममाकोदिं वाचः सत्यमशीमहे पशूनां रूपमन्नस्य मयि श्रीं शक्यतां कर्धमेनः प्रजा भूता मयि शम्भवकर्तमाम् वासय मे कुले मातरं बद्धमालिनी आपश्रुतं तु चिक्तानि चिक्लीतवसमे गृहे मातरं श्रियं वासय मे कुले आर्द्रां पुष्करिणीं पुष्टिं सुवर्णां हेममालिनीं सूर्यां हिरण्मयीं लक्ष्मीं जातवेदो महावः आर्द्रां यः कर्णेमिष्टिं पिङ्गलां पद्ममालिनीं चन्द्रां हिरण्मयीं लक्ष्मीं ध्यातवेदो महावः ताम आपह जातवेदो लक्ष्मीर्मणभगामिनीं यस्यां हिरण्यं प्रभोदङ्गावदास्योष्मान् विन्ध्येयं पुरुषानहम् महादेव्यै च विद्महे विष्णुपत्नी च धीमहि लक्ष्मीः प्रचोदयात् कात्यायनाय विद्महे कन्याकुमारी धीमहि दुर्गीः प्रचोदयात् हर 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 नमः पार्वतीपतये हर हर महादेव தென்னாடுடைய சிவனே போற்றி ஆட்டவர்க்கும் இறைவா போற்றி साम्बवनमेश्वराभ्यां नमो नमः ओम अभिषेकाराधना समर्पयामि गन्धकुङ्कुमपुष्पैः अलङ्कृत्य तदुपरि पुष्पैः सम्पूज्य